इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी आगामी शुक्रवासरे प्रधानमंत्री किसान सम्मान निधि इत्याख्यायाः योजनायाः माध्यमेन वित्तीय लाभस्य अग्रिमांश निस्तारयिष्यति। प्रधानमंत्री नरेन्द्र मोदी श्वः प्रातःकाले दृश्य श्रव्य परान्तर्जालीय माध्यमेन विश्वभारती विश्वविद्यालयस्य शान्तिनिकेतनस्य शताब्दी समारोहं सम्बोधयिष्यति। केन्द्रशासिते जम्मू काश्मीरे जनपद विकास परिषदः 80+200 आसनेषु अद्यावधि 67+200 आसनेभ्यः परिणामः घोषितः। तत्र भारतीय जनता पार्टी इत्यनेन दलेन अधिकानि 74 आसनानि विजितानि। स्वास्थ्य मन्त्रालयेन SRS कोविड 2 इति रोगाणुः निरीक्षणाय एका मानकीय संचालन प्रक्रिया प्रसारिता। अपि च कोरोना महामार्याः स्वस्थतामानं देशे 95.69 परिमितम् अस्ति। कोरोना महामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी आगामी शुक्रवासरे प्रधानमंत्री किसान सम्मान निधि इत्याख्यायाः योजनायाः माध्यमेन वित्तीय लाभस्य अग्रिमांशरूपेण 18,000 कोटि रूप्यकाणि निस्सारयिष्यति। प्रधानमन्त्रिणः अनेन निर्णयेन 9 कोट्याधिक कृषकाः लाभान्विताः भविष्यन्ति। श्रीमोदिना अस्य कार्यक्रमस्य आयोजनावसरे भिन्न भिन्न राज्येभ्यः 6 कृषकैः सह वार्तालापोऽपि विहितः। कृषकैः पीएम किसान इति विषयिक स्वानुभूत्यः प्रधानमन्त्रिणा सह वितरिता। प्रधानमन्त्रिणा च कृषिहिताय नितनीतिषु प्रकाशो पातितः। अनया योजनया लघुभ्यः सीमान्त कृषकेभ्यश्च प्रतिवर्ष 6,000 रूप्यकाणां वित्तीय लाभ प्रदीयते। दानञ्च साक्षात् लाभार्थिनः वित्तकोषे एव सन्दीयते। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातःकाले दृश्य श्रव्य परान्तर्जालीय माध्यमेन विश्वभारती विश्वविद्यालयस्य शान्तिनिकेतनस्य शताब्दी समारोहं सम्बोधयिष्यति। ध्यातव्यम् अस्ति यत् प्रधानमन्त्री अस्य विश्वविद्यालयस्य कुलाधिपतिः वर्तते। अवसरेऽस्मिन् पश्चिमबंगालस्य राज्यपालः जगदीप धनखडः केन्द्रीय शिक्षामन्त्री रमेश पोखरियाल निशंकवर्यः अपि भविष्यतः। ध्यानास्पदं वर्तते यत् अस्य विश्वविद्यालयस्य आधारशिला गतशताब्दस्य 21वें वर्षे गुरुदेव रवीन्द्रनाथ टैगोर वर्येण स्थापिता। गतशताब्दस्य 150वें वर्षे संसदः अधिनियमेन अयं केन्द्रीय विश्वविद्यालयः एवं राष्ट्रिय महत्वस्य संस्थानं च घोषितम्। केन्द्रशासिते जम्मू काश्मीरे जनपद विकास परिषदः 80+200 आसनेषु अद्यावधि 67+200 आसनेभ्यः परिणामः घोषितः। तत्र भारतीय जनता पार्टी इत्यनेन दलेन अधिकानि 74 आसनानि विजितानि। तत्रैव जम्मू काश्मीर नेशनल कॉन्फ्रेंस इति दलं 67 आसनानि जित्वा द्वितीयं स्थानं लब्धवान्। 49 आसनेषु निर्दलीय प्रत्याशिनः सफलतां प्राप्तवन्तः। अस्मिन् निर्वाचने महबूबा मुफ्ती महोदयायाः पीपुल डेमोक्रेटिक पार्टी इति दलेन 27 आसनानि प्राप्तानि। तत्र कांग्रेस दलेन अद्यावधि 26 पदेषु सफलता प्राप्ता। अवसरेऽस्मिन् जम्मू प्रान्ते वार्ता सम्मेलनम् उद्बोधयन् भारतीय जनता पार्टी इत्यस्य दलस्य वरिष्ठ नेत्रा अनुराग ठाकुरेण DDC परिणामस्य स्वागतं कृतम्। अपि च तेनोक्तं यत् जयोऽयं लोकतन्त्रस्य इति। अथ च दलस्य वरिष्ठः नेता रविशंकर प्रसादः प्रोक्तवान् यत् अस्य विजयस्य श्रेयः उत्साहवर्धिकायै सफलतायै नरेन्द्र मोदिनः नेतृत्वे चलायमानस्य अस्य सर्वकारस्य नीतिं दृष्टिकोणं प्रति मुद्रापयति। अस्मात्
परिणामात् केन्द्रस्य नीतिषु काश्मीराणां जनानां प्रबल परिवर्धते इति प्रतिपुष्टं प्राप्नोति। तेन निगदितं यत् परिणामानन्तरं अस्य पुष्टि अभवत् यत् गुपकार एलायंस इति संगठनं भारतीय जनता पार्टी दलस्य लोकप्रियतायाः साम्यत्वं कथमपि कर्तुं न शक्नोति इति। प्रियाः श्रोतारः, इमं प्रसारणं भवन्तः आकाशवाणीतः आकर्णयन्ति। देशे कोरोना स्वस्थता प्रतिशतता संवर्ध्य 95.69 परिमितम् अस्ति। विगते अहोरात्रे भूयोपि 26,000 जनाः स्वस्थीभूताः। स्वास्थ्य मन्त्रालयानुसारे स्वस्थीभूतानां जनानां संख्या संवर्ध्य 63,096,00,000 संजाता। सम्प्रति देशे संक्रमणग्रस्तानां कुलसंख्या इदानीं 89,30,002,00,000 विद्यते। विगतरात्रौ देशे 33,300 विषाणु दुष्प्रभाविताः कालकवलिताः अभवन्। भारतीय आयुर्विज्ञान अनुसंधान परिषदः विगते 24 होरासु प्रायशः 98,10,000,000 रोगिणां परीक्षणम् अभवत् इति उक्तम्। उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन प्रदेशस्य राजधान्यां कृषकान् सम्बोधयन् भणितं यत् नूतनानि कृषिविधेयकानि कृषकेभ्य अतिलाभदायकानि सन्ति, परं ये जनाः देशस्य कृषकाणां च हितं नेच्छन्ति ते विधेयकानां विरोधं कुर्वन्तः सन्ति। तेनोक्तं कश्चित् जनैः कृषकाः मार्गभ्रामिताः क्रियन्ते। तेनग्रे उक्तं यत् कृषिविपणानि पूर्ववत् कार्यं कुर्वन्ति स्थास्यन्ति, न्यूनतम समर्थन मूल्यमपि न निराक्रियते, अतः कृषिविधेयकै कृषकाणां कथमपि हानिः न भविष्यति। श्रीयोगिना कथितं यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वधायिना अनेन सर्वकारेण स्वतन्त्रतानन्तरं कृषकेभ्यः सर्वाधिक कल्याणकारी योजना स्वनीतौ योजिताः। तेनग्रेऽपि उक्तं यत् कृषिविधेयकानि कृषकं स्वोत्पादनानि कुत्रापि कस्मिन्नपि आपणे विपणे वा विक्रेतुं स्वतन्त्रः करोति, सक्षमश्च निर्पापयति। प्रदेशेऽस्मिन् कृषिविश्वविद्यालयाः कृषिविज्ञानकेन्द्राणि च कृषकाणाम् उत्थानाय पूर्णतः प्रयासरताः सन्ति। अयं सर्वकारः महान्तं कृषिनेतारः स्वर्गीय श्रीचौधरी चरणसिंहम् अनुगन्ता अस्ति। राष्ट्रः अद्य देशस्य पञ्चमं प्रधानमन्त्रिणः चौधरी चरणसिंहवर्यस्य जयन्त्यावसरे सश्रद्धं श्रद्धाञ्जलिम् अर्पयति। दिवसोऽयम् आराष्ट्रे कृषिदिवसरूपेण मान्यते। दिवसेऽस्मिन् प्रधानमन्त्रिणा नरेन्द्रमोदिना प्राक्तन प्रधानमन्त्रीं स्मरन् निगदितं यत् चौधरीवर्याः आजीवनं ग्रामाणां कृषकाणां च विकासैव संघर्षरताः आसन्। तैः स्वशासनकाले कृषकाणां लाभाय अनेकाः नीतयः समारब्धाः। दिवसेऽस्मिन् रक्षामन्त्रिणा राजनाथसिंहेन उक्तं यत् प्रधानमन्त्री श्रीनरेन्द्रमोदी चौधरीचरणसिंहवर्यस्य प्रेरणया एव कृषिवलानां हिताय नैके निर्णयाः नीतित्वेन नयति, येन न केनापि प्रकारेण कृषकाणाम् अहितं भवितुम् अर्हति। श्रीसिंहेन अग्रे उक्तं यत् अयं पूर्वप्रधानमन्त्री देशस्य सर्वाधिक सम्मानभाजनेषु कृषिनेत्रेषु अग्रणी आसीत्। श्रीचौधरीवर्येण जीवनं यावत् कृषकाणां समस्यानां समाधानाय तेषां कल्याणाय एव प्रयासाः विहिताः। कृषिदिवसस्य उपलक्ष्ये केन्द्रीय संसदीय कार्यमन्त्रिणा प्रहलाद जोशीवर्येण, केन्द्रीय मन्त्रिणा अर्जुन राम मेघवालेन च संसद भवनस्य केन्द्रीय कक्षे श्रीचौधरी चरणसिंहवर्यस्य चित्रे पुष्पाञ्जलिम् अर्पितवन्तौ। अवसरेऽस्मिन् लोकसभा सचिवालयद्वारा चौधरीवर्याधारिता एका पुस्तिका गणमान्य जनेभ्य अर्पिता। स्वास्थ्य मन्त्रालयेन सार्स कोविड 2 इति रोगाणो निरीक्षणाय एका मानकीय संचालन प्रक्रिया प्रसारिता। एतस्य सूचना इंग्लैण्ड देशद्वारा विश्व स्वास्थ्य संगठनाय दत्ता। संक्रमणोऽयं कोरोनातः अधिक दुष्प्रभावी अपि च युवावर्गाय अपि अधिक हानिदः सम्भविष्यति।